జై శ్రీమన్నారాయణ అందరికీ నమస్కారం మహావిష్ణు అవతారాలలో వరాహస్వామి అవతారం ఒకటి వరాహస్వామి యొక్క స్తోత్రాన్ని పఠించడం వల్ల భూమి యొక్క సంబంధించిన సమస్యలు ఏమైనా ఉంటే తొలగిపోయి మీ సొంతమవుతుంది ఆర్థిక ఇబ్బందులు ఉండవు ఈ స్తోత్రం నిత్యం పారాయణం చేయడం వల్ల కుటుంబ సమస్యలు తొలగిపోయి సంతోషంగా ఉండగలరు మీరు ఏ కార్యం తలపెట్టినా विजयम् मे सन्तम् ऋषयवूचो जितम् जितम् ते जितयज्ञभावना त्रयीम् तनुम् स्वम् परिधुन्वते नमः यद्रो मगर्तेषु निलील्युरद्वारः तस्मै नमः कारणसुका वै तन्ननु दुष्कृतात्मना देव देवयदत्वारात्मकम् चन्दांसि यस्य त्वचि बर्हिरो मास्वाज्यम् दृशि त्वम् चातुर्होत्रम् स्रुव ईशना रिडोधरे चामसः कर्णरन्द्रे प्राशित्रमाशीघ्रसनिग्रहस्तु ते यच्चर्वणम् ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपसदः शिरोधरम् त्वम् प्रायणीयोदयानि जिह्वा प्रवर्ग्यस्तव शीर्षकम् क्रतोः सव्यावसत्यम् चितयोसवो हि ते सोमस्तुरितः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वम् सर्वज्ञाक्रतुरिष्टबन्धनः नमो नमस्ते अखिलयम् त्र देवता द्रव्याय सर्वकृतविक्रियात्मने वैराग्यभक्त्यात्मजयानुभाविता ज्ञानाया विद्या गुरवे नमो नमः दंष्ट्राग्रकोट्या भगवंश्च यादृता विराजते भूत्सु भूधरा यता वनानि सरतो दतादृता मतम् गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयम् रूपमिदम् च सौकरम् भूमण्डलेनाततता दृतेन ते चकास्ति ढघनेन भूयसा कुलाचलेन्द्रस्य यतैव विभ्रमः संस्थापयैनाम् जयताम् सतस्तुषाम् लोकाया पत्नीमसि मातरम् पिता विधेया चास्यै नमसांसह त्वया यस्यां स्वतेजोऽग्निवारणावदाः कः श्रद्धाधितान्यतमस्तव प्रभो रसाम् गताय भुव उत्विबर्हणम् न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदम् ससृजेति विस्मयम् विदुन्वताविदमयम् निजम् वपुजनस्तपः सत्यनिवासिनो वयम् सटाशिखोद्धूतशिवाम्बुभिन्दुभिर् वंरुझ्यमानाभृशमीशपावितः ैभ्रष्टमतिस्तवैषते यः कर्माणम् पारमपारकर्मणः यद्योगमाय गुणयोगमोहितम् विश्वम् समस्तम् भगवान् विदेहिशम् इति श्रीमद्भागवते महापुराणे तृतीयस्कन्दे శ్రీవరాహ ప్రాతుర్భావో నామ త్రయోదశోధ్యాయ నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి